काव्यशास्त्रविनोदः चतुर्दशः पाठः। साक्षरा विपरीताश्चेद् राक्षसा एव केवलं सरसो विपरीतोऽपि सरसत्वं न मुञ्चति। वृक्षाग्रवासी न च पक्षिराजः त्रिनेत्रधारी न च शूलपाणिः त्वग्वस्त्रधारी न च सिद्धयोगी जलञ्च बिभ्रन्न घटो न मेघः। तातेन कथितं पुत्र पत्रं लिख ममाज्ञया न तेन लिखितं पत्रं पितुराज्ञा न लङ्घिता। न तस्यादिर्न तस्यान्तः यो मध्ये तस्य तिष्ठति। तवाप्यस्ति ममाप्यस्ति यो जानाति स पण्डितः। मृगमिनसज्जनानां तृणजलसन्तोषविहितवृत्तीनां लुब्धकधीवरपिशुना निष्कारणवैरिणो जगति। गङ्गायाश्चञ्चलतरे वारिणि प्रतिबिम्बितं शोभते तारकायुक्तं शतचन्द्रं नभस्थलं। यद्वक्त्रं मुहुरीक्षसेन धनिनां वृषेण चाटुन्मृषा नैषां गर्ववचः शृणोषि न च तान् प्रत्याशया धावसि। काले बालतृणानि खादसि परं निद्रासि निद्रागमे। तन्मे ब्रूहि कुरंगपुत्र भवता किं नाम तप्तं तपः।